உடம்பெவரீர் உழிதொரும் வாழ்ந்திடுகவே யதுசார்வபௌமனே திருமஞ்சனம் கண்டருளவே ஜய விஜயீ பவா. ஹரிः ஓம். சன்னோ மித்ரः संवरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः. नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम्. ॐ शान्ति शान्ति शान्तिः. शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राफलम् सामसन्धानः इत्युक्तः शिक्षाध्यायः. सहनौ यशः सहनौ ब्रह्मवर्चसम् अथादस्संहिताया उपनिषदं व्याख्यास्यामः. पञ्चस्वधिकरणेषु अधिलोकमधिद्यौतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासंहिता इत्याचक्षते. अथादिलोकम् पृथिवी पूर्वरूपम् द्यौरुत्तररूपम् आकाशः सन्धिः वायुः सन्धानः इत्यधिलोकम्. अथादिज्योतिषम् अग्निः पूर्वरूपम् आदित्यवुत्तररूपम् आपः सन्धिः वैद्युतः सन्धानम् इत्यधिज्योतिषम्. अथादिविद्यम् आचार्यः पूर्वरूपम् अन्देवास्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्यम्. अथाधिप्रजम् माता पूर्वरूपम् विदोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम्. अथाध्यात्मम् अधराहनुः पूर्वरूपम्